शरतो भाद्रपदमासे शुक्लपक्षे मध्या नवम्यां वासरः वासरस्तु शुभवासरे शुभनक्षत्रे शुभयोगे शुभकर्मये पुण्यः विशेषण विशिष्टायां शुभतिथौ श्रीमान् गोत्रः शुभतिथौ श्रीमान् गोत्रः सनपगानि गोत्रः वीरभद्रं नामधेयः धर्मपत्न्याः निर्मला नामवत्याः आयुष्याभिवृद्ध्यर्थं कुमारस्य श्रीकांत नामधेयस्य धर्मपत्न्याः नागरत्नं नामवत्याः आयुष्याभिवृद्ध्यर्थं यजमानस्य श्रीमान् गोत्रवत्याः मुच्चम्मा नामवत्याः देह आरोग्यता सिद्ध्यर्थं चपन् मम अस्माकं सहकुटुम्बानाम् आयुष्य अभिवृद्ध्यर्थं मम क्षेम स्थैर्य धैर्य विजय अभय आयुरारोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्मार्थ काम्य मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं इष्टकाम्यार्थ सिद्ध्यर्थं राजद्वारे